श्रीगणेशाय नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हरि ओम श्री परमात्मने नमः। आज आम चतुर्थ अध्यायर अवशिष्ट श्लोक जोटा कि 20 रु 42 पर्यंत अच्छे आज आम संपूर्ण करवा। ओम नमो भगवते वासुदेवाय। निराशीर्यत चित्तात्मा त्यक्त सर्व परिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छलाभसन्तुष्टो द्वन्द्वातीतो विमश्चरः क्षमः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञयाचरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना। दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनीन्द्रियाणि अन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संस्थितव्रताः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपरे नियताहाराः प्राणं प्राणेषु जुह्वति। सर्वेप्येते यज्ञविदो यज्ञक्षेपितकल्मषाः यज्ञशिष्टामृतभुजो यन्ति ब्रह्म सनातनं। नयं लोकस्य यज्ञस्य कुतन्यः पुरुषोत्तम। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमुच्यसे। श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परं तप। सर्वं कर्माक्षिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदिच्छन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः। यद्ज्ञात्वा न पुनर्मोहमेवं यस्यसि पाण्डव। येन भूतान्यशेषेण द्रक्ष्यस्यात्मात्मन्यथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवनैव वृजेनं सन्तरिष्यसि। यथैधांसि समिधोऽग्निर्भस्मसात् कुरुते अर्जुन। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं तद्वित्रं इह विद्यते। तत् स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। यज्ञश्च अश्रद्धधानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योगसन्न्यस्तकर्माणं ज्ञानसंच्छेन संशयम्। आत्मबन्धं न कर्माणि निबध्नन्ति धनञ्जय। तस्मात् ज्ञानसम्भूतं हृत्स्थं ज्ञानस्य नात्मनः। चित्तेनं संशयं योगम् अतिष्ठ उत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। हरि ओम।
सुविता सुगितकर्तव्या किमन्यैः शस्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद् विनिसृता भीमस्यापि रणभङ्गो मुनिरपि मतिभ्रमः यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। हरिः ओं। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। हरिः ओं।